ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಕೆಲವು ಪಾಪಗಳನ್ನು ಮನುಷ್ಯ ಜೀವನದಲ್ಲಿ ಮಾಡಲೇಬಾರದು ಆ ಪಾಪಗಳಲ್ಲಿ ಗುರುಗಳಿಗೆ ಸಂಬಂಧಿಸಿದ ಒಂದು ಪಾಪವೂ ಇದೆ ಅದನ್ನು ವಿಡಿಯೋದಲ್ಲಿ ಮುಂದೆ ಹೇಳುತ್ತೇನೆ ಪ್ರತಿ ಗುರುವಾರ ಈ ಶಕ್ತಿಶಾಲಿ ದೋಷಹರ ರಾಘವೇಂದ್ರ ಮಂತ್ರವನ್ನು ಭಕ್ತೆಯಿಂದ ಕೇಳಿದರೆ ಎಲ್ಲ ರೀತಿಯ ದೋಷ ಶೀಘ್ರದಲ್ಲಿ ಪರಿಹಾರವಾಗುತ್ತವೆ ಗುರುಗಳ ಮಹಾ ಅನುಗ್ರಹ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ಎಲ್ಲ ದಿಕ್ಕುಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ ಈಗ ಮನುಷ್ಯರು ಮಾಡಬಾರದಾದ ಗುರುಗಳಿಗೆ ಸಂಬಂಧಿಸಿದ ಪಾಪ ಯಾವುದು ಎಂದು ಹೇಳುತ್ತೇನೆ ಆ ಪಾಪ ಗುರುಗಳ ಸಂಪತ್ತಿನ ಮೇಲೆ ದೃಷ್ಟಿ ಇಟ್ಟುಕೊಂಡಿರುವುದು ಗುರುಗಳ ಸಂಪತ್ತು ತನಗೆ ಸಿಗಬೇಕು ಅನ್ನುವ ಆಸೆ ಇಟ್ಟುಕೊಳ್ಳುವುದು ಮಹಾನ್ ಪಾಪ ಗುರುಗಳ ಸಂಪತ್ತಿನಲ್ಲಿ ಅವರ ಪತ್ನಿ ಹಾಗೂ ಧನ ಸಂಪತ್ತು ಕೂಡ ಸೇರಿದೆ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಹೇರಂಬಾ ಎಂದರೇನು ಅಂತ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರಾಗೆ ಉತ್ತರ ದುರ್ಬಲರನ್ನು ರಕ್ಷಿಸುವವರು ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಗುಡ್ಡಪ್ಪ ಪಿ ಚೌಟ್ಕಿ ಗುಡ್ಡಪ್ಪ ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ಎಂದು ಹೇಳುತ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡೋಣ ಗುರು ರಾಘವೇಂದ್ರರು ಯಾವ ರಾಜ್ಯದಲ್ಲಿ ಹುಟ್ಟಿದರು ಎ ಕರ್ನಾಟಕ ಬಿ ಆಂಧ್ರ ಪ್ರದೇಶ ಸಿ ಮಧ್ಯಪ್ರದೇಶ ಡಿ ತಮಿಳುನಾಡು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳುತ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ದೋಷಹರ ರಾಘವೇಂದ್ರ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳೋಣ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಗುರುವೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸೊಬ್ಬರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಕ್ಲೆಕ್ ಮಾಡಿ ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನಿಖಿಲೇಂದ್ರಿಯ ದೋಷಗ್ನೋ ಮಹಾನುಗ್ರಹ ಕೃದ್ಗುರು अदश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषग्नो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः महा। निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषग्नो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् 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 ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषग्नो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषग्नो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो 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 महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् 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 ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषग्नो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषग्नो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषग्नो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो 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 महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः महा। निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः महा। निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषग्नो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषघ्नो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो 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 महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषग्नो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं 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 चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषग्नो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अदश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषज्ञो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषग्नो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनुदितम् ॐ श्रीराघवेन्द्राय नमः निखिलेन्द्रियदोषग्नो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरमनूदितम् ॐ श्रीराघवेन्द्राय नमः